पार्वती शास्त्रागं प्रणमाम्यहं प्रपूज्यं विश्ववन्ध्यं विष्णुशम्भो प्रियं सुतं शिवप्रसादनिरतं शास्त्रारं प्रणमाम्यहं वर्तमातङ्गगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्त्रारं प्रणमाम्यहम् अस्मत्कुलेश्वरं देवम् अस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्त्रारं प्रणमाम्यहम् आन्येशवंशतिलकं केरळे केलिविग्रहम् आत्रत्राणपरं देवं शास्त्रारं प्रणमाम्यहम् पञ्चरत्नाख्यमेतद्यो नित्यं स्तोत्रपठेन्नरः तस्य प्रसन्नो भगवान् शास्त्रावसति मानसे ॐ श्री भूतनाथसदानन्द सर्वभूतदयापरा यक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः ॐ श्री भूतनाथसदानन्द सर्वभूतदयापरा यक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः पूज्यं शान्तमानस संस्थितं भक्तौपपापहन्तारम् अय्यप्पं प्रणमाम्यहम् अरुणोदय संकाशं नीलकुण्डलधारिणं नीलाम्बरधरं देवं वन्देऽहं ब्रह्मनन्दनम् शावबाणं वामहस्ते रौण्यवेत्रं च दक्षिणे विलसत्कुण्डलधरं वन्देऽहं विष्णुनन्दनम् व्याघ्रारूढं रक्तनेत्रं स्वर्णमाला विभूषणं वीरपट्टधरं घोरं वन्देऽहं शम्भुनन्दनम् किन्योढ्यानभूषेणं पूर्णचन्द्रनिभाननं किरातरूपशास्तारं वन्देऽहं पाण्ड्यनन्दनम् भूतभेतालसंसेव्यं काञ्चनाद्रिनिवासिनं मणिकण्ठमिति वन्देऽहं शक्तिनन्दनम् धन्वन्तरी माता पिता रुद्रो विषक्नवः शास्त्रारत्वम् अहं वन्दे महावैद्यं दयानिधे आस्यामकोमलविशालतनं विचित्रं वासवमसानुवर्णोत्पलदामहस्तम् उत्तुङ्गरत्नमकुटं कुटिलाग्रकेशं शास्तारविष्टवरदं शरणं प्रपद्ये शंकराय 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 मंगलम शंकरी मनोहराय शाश्वताय मंगलम गुरुवराय मंगलम नताकेय मंगलम राजराम मंगलम रामकृष्ण मंगलम अय्यप्पा मंगलम मणिकंठ मंगलम शबरीशा मंगलम नाथाय मंगलम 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 नित्यजय मंगलम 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 नित्यशुभा मंगलम योगिनंति भक्तुలకు శుభమంగళం योगिनंति भक्तुలకు శుభమంగళం మాధుర్య స్వామికి జయమంగళం మంగళం మంగళం నిత్యజయ మంగళం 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 నిత్యశుభా మంగళం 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 నిత్యశుభా మంగళం మంగళ స్వరూపుడే